पञ्चमोऽध्यायः। सूत उवाच पितर्ह्युपरते तेन जननी ताडिता वृषं क्व वित्तं तिष्ठति ब्रूहि हनिष्ये लत्तया न चेत् इति तद्वाक्यसन्त्रासाञ्जनन्यः पुत्रदुःखतः कूपे पातकृतो रात्रौ तेन सा निधनं गता। गोकर्णस्तीर्थयात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि बान्धवः। धुन्धुकारे गृहे तिष्ठत् पञ्चपुंह्यवधूवृतः अत्युग्रकर्मकर्ता च तत्पोषणविमूढधीः। एकदा कुलटास्तास्तु भूषणान्यभिलिप्सवः तदर्थं निर्गतो गेहात् कामान्धो मृत्युमस्मरन् यतस्ततश्च संहृत्य वित्तं वेस्म पुनर्गतः ताभ्यो यच्छत्सु वस्त्राणि भूषणानि कियन्ति च। बहुवित्तचयं दृष्ट्वा रात्रौ नार्यो व्यचारयन् चौर्यं करोत्यशौ नित्यमतो राजा ग्रहीष्यति। वित्तं भ्रत्वा पुनश्चैनं मारयिष्यति निश्चितम् अतोऽर्थगुप्तये गूढमस्माभिः किं न हन्यते। निहत्यैनं गृहीत्वार्थं यास्यामो यत्र कुत्रचित् इति तानिश्चयं कृत्वा सुप्तं संवद्य रश्मिभिः पाशं कंठे निधायास्य तन्मृत्योमपचक्रमुः त्वरितं न ममाराशौ चिन्तायुक्तास्तदाभवन्। तप्ताङ्गारसमूहांश्च तन्मुखे हि विचिक्षुपुः अग्निज्वालातिदुःखेन व्याकुलो निधनं गतः। तं देहं मुमुचो गर्ते प्रायः साहसिका स्त्रियः न ज्ञातं तद्रहस्यं तु केनापीदं तथैव च। लोकैः पुष्टा वदन्ति स्म दूरं यातः प्रियो हिनः आगमिष्यति वर्षेऽस्मिन् वित्तलोभविकर्षितः। स्त्रीणां नैव तु विश्वासं दुष्टानां कारयेद्बुधः विश्वासे यस्थितो मूढः स दुःखैः परिभूयते। सुधामयं वचो यासां कामिनां रसवर्धनं हृदयं क्षुरधाराभं प्रियः को नाम योषितां। संवृत्य तायाता कुलटा बहुभर्तृकाः धुन्धुकारी बभूवाथ महान् प्रेतः कुकर्मतः। वात्यारोपधरो नित्यं धावन् दशदिशोऽन्तरं शीतातपपरिक्लिष्टो निराहारः पिपासितः न लेभे शरणं क्वापि हादैवेति मुहुर्वदन् कियत्कालेन गोकर्णो मृतं लोकादबुध्यत। अनाथं तं विदित्वैव गया श्राद्धमचीकरत् यस्मिन् तीर्थे तु संयाति तत्र श्राद्धमवर्तयत्। एवं भ्रमन् स गोकर्णः स्वपुरं समुपेयिवान् रात्रौ गृहाङ्गणे स्वप्तुमागतो लक्षितः परैः तत्र सुप्तं स विज्ञाय धुन्धुकारे स्वबान्धवम् निशीथे दर्शयामास महारौद्रतरं बभुः। सकृन्मेष सकृद्दस्ति सकृच्च महिषोऽभवत् सकृदिन्द्र सकृच्चाग्निः पुनश्च पुरुषोऽभवत्। वैपरीत्यमिदं दृष्ट्वा गोकर्णो धैर्यसंयुतः अयं दुर्गतिकः कोऽपि निश्चत्याथ त्वमब्रवीत्। गोकर्ण उवाच कस्त्वमुग्रतरो रात्रौ कुतो यातो दशामि मां किं वा प्रेतः पिशाचो वा राक्षसोऽसीति संसनः। सूत उवाच एवं पृष्टस्तदा तेन रुरोदोच्चैः पुनः पुनः अशक्तो वचनोच्चारे संज्ञामात्रं चकारः। ततोऽञ्जलौ जलं कृत्वा गोकर्णस्तमुदीरयत् तत्सेकाद्गतपापोऽसौ प्रवक्तुमुपचक्रमे। प्रेत उवाच अहं भ्राता त्वदीयोऽस्मि धुन्धुकारेति नामतः स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया। कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसकः सोऽहं स्त्रीभिर्दुःखेन मारितः। अतः प्रेतत्वमापन्नो दुर्दशां च वहाम्यहं वाताहारेण जीवामि दैवाधीना फलोदयात्। अहो बन्धो कृपासिन्धो भ्रातर्मामाशु मोचय। गोकर्णो वचनं श्रुत्वा तस्मै वाक्यमथाब्रवीत्। गोकर्ण उवाच त्वदर्थं तु गयापिण्डो मया दत्तो विधानतः
तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महात्। गया श्राद्धान्न मुक्तिश्चेदुपायो नापरस्त्विह। किं विधेयं मया प्रेत तत्त्वं वद सविस्तरम्। प्रेत उवाच गया श्राद्धशतेनापि मुक्तिर्मे न भविष्यति। उपायमपरं किञ्चित् त्वं विचारय साम्प्रतम्। इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः। शतश्राद्धैर्न मुक्तिश्चेदसाध्यं मोचनं तव। इदानीं तु निजं स्थानमातिष्ठ प्रेतनिर्भयः। त्वन्मुक्तिसाधकं किञ्चिदाचरिष्ये विचार्य च। धुन्धुकारे निजस्थानं तेनादिष्टस्ततो गतः। गोकर्णश्चिन्तयामास तां रात्रिं न तदध्यगात्। प्रातस्तमागतं दृष्ट्वा लोकाः प्रीत्या समागताः। तत्सर्वं कथितं तेन यज्जातं च यथानिशि। विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः। तन्मुक्तिं नैव ते पश्यन्तः शास्त्रसञ्चयान्। ततः सर्वैः सूर्यवाक्यं तन्मुक्तौ स्थापितं परम्। गोकर्णस्तम्भनं चक्रे सूर्यवेगस्य वै तदा। तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकम्। तच्छ्रुत्वा दुरतः सूर्यः स्फुटमित्यभ्यभाषत। श्रीमद्भागवतान्मुक्तिः सप्ताहं वाचनं कुरु। इति सूर्यवचः सर्वैर्धर्मरूपं तु विश्रुतम्। सर्वैः ब्रुवन् प्रयत्नेन कर्तव्यं सुकरं त्विदम्। गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः। तत्र संश्रवणार्थाय देशग्रामाज्जना युयुः। पङ्ग्वन्धवृद्धमन्दाश्च तेऽपि पापक्षयाय वै। समाजस्थो महान् जातो देवविस्मयकारकः। यदैवासनमास्थाय गोकर्णो कथयत्कथाम्। सप्रेतोऽपि तदा यातस्थानं पश्यन्नितस्ततः। सप्तग्रन्थियुतं तत्र पश्यत्कीचकमुच्छ्रितम्। तन्मूलच्छिद्रमाविश्य श्रवणार्थं स्थितो ह्यसौ। वातरूपी स्थितं कर्तुमशक्तो वंशमाविशत्। वैष्णवं ब्राह्मणं मुख्यं स्तोत्रं परिकल्प्य सः। प्रथमस्कन्धतः स्पष्टमाख्यानं धेनुजोऽकरोत्। दीनान्ते रक्षिता गाथा तदा चित्रं बभूवः। वंशैकग्रन्थिभेदोऽभूत् सशब्दं पश्यतां सताम्। द्वितीयेन्नीं तथा सायं द्वितीयग्रन्थिभेदनम्। तृतीयेन्नी तथा सायं तृतीयग्रन्थिभेदनम्। एवं सप्तदिनेश्चैव सप्तग्रन्थिविभेदनम्। कृत्वा सद्वादशस्कन्धश्रवणात् प्रेततां जहौ। दिव्यरूपधरो जातस्तुलसीदाममण्डितः। पीतवासागनश्यामो मुकुटे मुण्डलान्वितः। न नाम भ्रातरं सद्यो गोकर्णमिति चाब्रवीत्। त्वयाहं मोचितो बन्धो कृपया प्रेतकस्मलात्। धन्या भागवती वार्ता प्रेतपीडाविनाशिनी। सप्ताहोऽपि तथा धन्यः कृष्णलोकफलप्रदः। कम्पन्ते सर्वपापानि सप्ताहश्रवणे स्थिते। अस्माकं प्रलयं सद्यः कथा चेयं करिष्यते। आर्द्रं शुष्कं लघुस्थूलं वाङ्मनः कर्मभिः कृतं। श्रवणं विदहेत् पापं पावकः समिदो यथा। अस्मिन्मयि भारते वर्षे सूरेभिर्वेदसंसदि। अकथाश्रावणीं पुंसां निष्फलं जन्म कीर्ततम्। किं मोहतो रक्षते न सुपुष्टेन बलीयसा। अध्रुवेण शरीरेण शुकशास्त्रकथां विना। अस्थिस्तम्भं स्नायुबद्धं मांसशोणितलेपितं। चर्मावनद्धं दुर्गन्धं पात्रमुत्रपरीशयोः। जराशोकविपाकार्तं रोगमन्दिरमातुरं। दुष्पूरं दुर्धरं दुष्टं सदोषं क्षणभङ्गुरं। कृमे विद्भस्मसंज्ञान्तं शरीरमिति वर्णितम्। अस्थिरेण स्थिरं कर्म कुतोऽयं साधयन्न हि। यत्प्रातः संस्कृतं चान्नं सायं तच्च विनश्यति। तदीयरससम्पुष्टे काये का नाम नित्यया। सप्ताहश्रवणाल्लोके प्राप्यते निकटे हरिः। अतो दोषनिवृत्त्यर्थमेतदेव हि साधनम्।
बुद्बुदा इव तोयेषु मशका इव जन्तुषु जायन्ते मरणः यैव कथाश्रवणवर्जितः जलस्य शुष्कवंशस्य यत्र ग्रन्थिविभेदनं चित्रं किमु तदा चित्तग्रन्थिभेदः कथाश्रवात् विद्यते हृदयग्रन्थिश्चिन्त्यन्ते सर्वसंशया क्षीयन्ते चास्य कर्माणि सप्ताहश्रवणे कृते संसारकर्दमालेपप्रक्षालन पठीयसे कथातीर्थे स्थिते चित्ते मुक्तिरेव बुधैः स्मृता एवं ब्रुवति वैतस्मिन् विमानमागमत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरदीप्तिमण्डलं सर्वेषां पश्यतां भेजे विमानं धुन्धुलीसुतः विमाने वैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत् गोकर्ण उवाच अत्रैव बहवः सन्ति श्रोतारो मम निर्मलाः आनीतानि विमानानि न तेषां युगपत्कुतः श्रवणं समभावेन सर्वेषामिह दृश्यते फलभेदः कुतो जातः प्रब्रुवन्तु हरिप्रियाः हरिदास ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः श्रवणं तु कृतं सर्वैर्न तथा मननं कृतं फलभेदस्ततो जातो भजनादपि मानद सप्तरात्रमुपोष्यैव प्रेतेन श्रवणं कृतं मननादि तथा तेन स्थिरचित्ते कृतं वृषम् अदृढं च हतं नानं प्रमादेन हतं श्रुतं संदिग्धो हि हतो मन्त्रो व्यग्रचित्तो हतो जपः अवैष्णवो हतो देशो हतं श्राद्धमपात्रकम् हतमश्रोत्रिणे दानमनाचार हतं कुलं विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना मनोदोषश्जयश्चैव कथायां निश्चला मतिः एवमहधिकृतं चेत् स्यात् तदा वै श्रवणे फलम् पुनः श्रवान्ते सर्वेषां वैकुण्ठे वसतिर्ध्रुवम् गोकर्णः तव गोविन्दो गोलोकं दास्यति स्वयम् एवमुक्त्वा ययुः सर्वे वैकुण्ठं हरिकीर्तनाः श्रावणे मासि गोकर्णः कथामूचे तथा पुनः सप्तरात्रवतीं भूय श्रवणं तैः कृतं पुनः कथासमाप्तौ यज्जातं श्रूयतां तच्च नारद विमानैः सह भक्तैश्च हरिराविर्बभूवः जयशब्दा नमः शब्दास्तत्रासन् बहवस्तदा पाञ्चजन्यध्वनिं चक्रे हर्षात् तत्र स्वयं हरिः गोकर्णं तु समालिङ्ग्य करोत्स्वसदृशं हरिः श्रोतॄनन्यान् घनश्यामान् पीतकौशेयवाससः किरीटेन कुण्डलेनस्तथा चक्रे हरिक्षणात् तद्ग्रामे ये स्थिता जीवा अश्वचाण्डालजातयः विमाने स्थापितास्तेऽपि गोकर्णकृपया तदा प्रेषिता हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन स गोपालो गोलोकं गोपवल्लभम् कथाश्रवणतः प्रीतो निर्ययौ भक्तवत्सलः अयोध्यावासिनः पूर्वं यथा रामेण सङ्गताः तथा कृष्णेन ते नीता गोलोकं योगिदुर्लभम् यत्र सूर्यस्य सोमस्य सिद्धानां न गतिः कदा तं लोकं हि गतास्ते तु श्रीमद्भागवतस्रवात् भ्रुमोद्यते किं फलवृन्दमुज्ज्वलं सप्ताहयज्ञेन कथासु सञ्चितम् कर्णेन गोकर्णकथाक्षरय्यैः पीतश्च ते गर्भगता न भूयः वाताम्बुपर्णाशनदेहशोषणैस्तपोभिरुग्रैश्चिरकालसञ्चितैः योगैश्च संयान्ति न तां गतिं वै सप्ताहगाथाश्रवणेन यान्ति याम् इतिहासमिमं पुण्यं साण्डिल्योऽपि मुनीश्वरः पठते चित्रकूटस्थो ब्रह्मानन्दपरिप्लुतः आख्यानमेतत्परमं पवित्रं श्रुतं सकृद्वै विदहेदघौघं श्राद्धे प्रयुक्तं पितृतृप्तिमावहेन्नित्यं सुपाठादपुनर्भवं च जय जय श्रीपद्मपुराणे उत्तरे खण्डे श्रीमद्भागवतमाहात्म्ये गोकर्णमोक्षवर्णनं नाम पञ्चमोऽध्यायः। श्रीकृष्णार्पणमस्तु।